ओम ब्रह्मादीना गुरुर्भुवः इंद्रावरुणं देवान्तरात्रमणमन्तगाय सर्वेश्वराय सदाशिवाय श्रीमन् महादेवाय महासेनाधिपतये तन्नो षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे ब्रह्मरक्षाय धीमहि तन्नो शास्त्रस्ताधिमुदाजहार चक्रप्रविद्वान्मृतजस्रस्वः अनेकं विद्वानाः कृतं निवभवति नान्यः स्पन्दहजनाय विद्यते ॐ दक्षिणघ्नवदने दैवेः स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगावेदयम् शन्नो अस्मत्त्रिपदेः शं जगस्पतिः ॐ शान्तिः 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 शासनादशमे हवे तस्मात् विराजधारत विराजो अधिपूरुषः सजातो यत्पुरुषेण हविषः देवा यज्ञवदम्बद वसन्त पृथस्सामानिजिग्निरे चन्दावंशजिग्निरे गावो मजिग्निरे तस्मात् जाता अधारिव्यः चन्द्रमानासो जातः चक्षुः सूर्यो अध्यायनः मुखादिन्द्रश्चाहान्तम् चक्रप्रविद्वान् देहानन्दिहिमानिष्ठिमन्ते यत्र पूर्वे साध्यासन्ति देवाः अद्भुतसम्भूतः पृथिव्यैरुताश्च विश्वकर्मा समवस्तुताग्रे तस्या विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाः वेदं पुरुषं महान्तम् शांतिरस्तु पुष्टिरस्तु वृष्टिरस्तु अविघ्नमस्तु सविघ्नमस्तु धनधान्य समृद्धिसिद्धिरस्तु श्रीमहासिद्धेश्वर सर्वतं परिपूर्णतानुग्रहाय सिद्धिरस्तु अपूर्णघोरघोरतरग्रहाय